श्रीजगदम्बायै नमः। अथ एकादशोऽध्यायः। श्रीनारायण उवाच भारत आख्ये च वर्षे अस्मिन् अहम् आदिजपूरुषः तिष्ठामि भवता चैव स्तवनं क्रियते अनिशम्। नारद उवाच ॐ नमो भगवते उपशमशीलाय उपरथ अनात्म्याय नमः अकिञ्चन वित्ताय ऋषिऋषभाय नरनारायणाय परमहंस परमगुरवे आत्मा राम अधिपतये नमो नमः इति। कर्ता अस्य सर्गादिषु यः न बध्यते न हन्यते देहगतोऽपि दैहिकैः द्रष्टुः न दृश्यस्य गुणैः विदुष्यते तस्मै नमः असक्तविविक्तसाक्षिणे। इदं हि योगेश्वरयोगनैपुणं हिरण्यगर्भः भगवान् जगादयत् यद् अन्तकाले त्वयि निर्गुणे मनः भक्त्या ददीत उज्जित दुष्कलेवरः। यथा ऐहिक अमुष्मिक कामलम्पटः सुतेषु दारेषु धनेषु चिन्तयन् शङ्केत विद्वान् कूकलेवर अत्ययात् यः तस्य यत्नः श्रम एव केवलम्। तन्नः प्रभो त्वं कूकलेवर अर्पितां त्वन्मायया अहं ममताम् अदोक्षज भिन्द्यामयेन आशु वयं सुदुर्भिदा विदेहि योगं त्वयि नः स्वभावजम्। एवं स्तौति सदा देवं नारायणम् अनामयं नारदः मुनिशार्दूलः प्रज्ञात अखिलसारदृक्। अस्मिन् वै भारते वर्षे शरीरशैलास्तु सन्ति तान् प्रवक्ष्यामि देवर्षे शृणुष्व एकाग्रमानसः। मलयः मङ्गलप्रस्थः मैनाकश्च त्रिकूटकः ऋषभः कूटकः कोल्लः सख्यः देवगिरिः तथा ऋष्यमूकश्च श्रीशैलः व्यङ्कटाद्रि महेन्द्रकः वारिदारश्च विन्द्यश्च मुक्तिमान् ऋक्षपर्वतः पारियात्रः तथा द्रोणः चित्रकूटगिरिः तथा गोवर्धनः रैवतकः ककुभः नीलपर्वतः गौरमुखश्च चन्द्रकीलः गिरिः कामगिरिः तथा एते च अन्ये अपि असङ्ख्याता गिरयः बहुपुण्यदाः। एतद् उत्पन्नसरितः शतशः अथ सहस्रशः पान अवगाहन स्नान दर्शन उत्कीर्तनैरपि नाशयन्ति च पापानि त्रिविधानि शरीरिणां ताम्रपर्णी चन्द्रवशा कृतमालावटोदका वैहायसी च कावेरी वेणा चैव पयस्विनी तुङ्गभद्रा कृष्णवेणा शर्करावर्तका तथा गोदावरी भीमरती निर्विन्द्या च पयोष्णिका तापी रेवा च सुरसा नर्मदा च सरस्वती चर्मण्वती च सिन्धुश्च अन्धशोणौ महानदौ ऋषिकुल्या त्रिसामा च वेदस्मृतिः महानदी कौशिकी यमुना चैव मन्दाकिनी दृषद्वती गोमती सरयूरोदवती सप्तवती तथा सुषोमा च शतदृश्च चन्द्रभागा मरुद्वृदा वितस्ता च असिक्नी च विश्वा च इति प्रकीर्तिताः। अस्मिन् वर्षे लब्धजन्म पूरुषैः स्वस्वकर्मभिः शुक्ललोहितकृष्ण आख्यैः दिव्यमानुषनारकाः भवन्ति विविधा भोगाः सर्वेषां च निवासिनां यथा वर्णविधानेन अपवर्गः भवति स्फुटम्। एतदेव च वर्षस्य प्राधान्यं कार्यसिद्धितः वदन्ति मुनयः वेदवादिनः स्वर्गवासिनः। अहो अमीषां किम् अकारी शोभनं प्रसन्न येषां स्वित् उत स्वयं हरिः यैः जन्मलब्धं नृषु भारत अजिरे मुकुन्द सेवा औपैकं स्पृहाहीनः किं दुष्करैः नः क्रतुभिः तपोव्रतैः दानादिभिः वा द्युजयेन फल्गुना न यत्र नारायणपादपङ्कजस्मृतिः प्रमुष्ट अतिशय इन्द्रिय उत्सवात् कल्पायुषां स्थानजयात् पुनर्भवात् क्षण आयुषां भारत भूजयोः वरम् शनेन मर्थ्येन कृतं मनस्विनः सन्न्यस्य संयाति अभयं पदं हरेः न यत्र वैकुण्ठकथा सुधा आपगाः न साधवः भागवताः तद् आश्रयाः न यत्र यज्ञेशमकाः महोत्सवाः सुरेशलोको अपि न वै स सेव्यताम्।
प्राप्ता नृजातिं तु इह ये च जन्तवः ज्ञानक्रिया द्रव्यकलापसंवृतां न वय्यतेरन्न पुनः भवायते भूयः वनौका इव यान्ति बन्धनं यैः श्रद्धया बर्हिषि भागशः हविः निरुक्तम् इष्टं विधि मन्त्रवस्तुतः एकः पृथङ्नामभिः आहुतः मुधा गृह्णाति पूर्णः स्वयम् आशिषां प्रभुः सत्यं दिशति अर्तितं अर्तितः नृणां नैव अर्थदः यत् पुनः अर्तिता यतः स्वयं विदत्ते भजताम् अनिच्छताम् इच्छापिदानं निजपादपल्लवं यदि अत्र नः स्वर्गसुख अवशेषितं सुइष्टस्य पूर्तस्य कृतस्य शोभनं तेन अब्जनाभे स्मृतिमत् जन्म नः स्यात् वर्षे हरिः भजतां शं तनोति। श्रीनारायण उवाच एवं स्वर्गगता देवाः सिद्धाश्च परमर्षयः प्रवदन्ति च माहात्म्यं भारतस्य सुशोभनं जम्बूद्वीपस्य च अष्टौ हि उपद्वीपाः स्मृता परे हयमार्ग अन्वशोदद्भिः सागरैः परिकल्पिताः स्वर्णप्रस्थः चन्द्रशुक्र आवर्तन रमणकौ मन्दर उपाख्य हरिणः पाञ्चजन्यः तथैव च सिंहलश्चैव लङ्का इति उपद्वीप अष्टकं स्मृतम् जम्बूद्वीपस्य मानं हि कीर्तितं विस्तरेण च अतः परं प्रवक्ष्यामि प्लक्षादिद्वीपषट्ककम् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायाम् अष्टमस्कन्धे भुवनकोशवर्णने भारतवर्षवर्णनं नाम एकादशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ द्वादशोऽध्यायः। श्रीनारायण उवाच जम्बूद्वीपः यथा च अयं यत्प्रमाणेन कीर्तितः तावता सर्वतः क्षार उदधिना परिवेष्टितः जम्बू आख्येन यथा मेरुः तथा क्षारोदकेन च क्षारोदधिस्तु द्विगुणः प्लक्षाख्येन उपवेष्टितः यथा एव परिका बाह्य उपवनेन हि वेष्ट्यते प्लक्ष आख्यश्च स्वयं जम्बुप्रमाणः द्वीपरूपदृक् हिरण्मयः अग्निः तत्र एव तिष्ठति इति विनिश्चयः प्रियव्रतात्मजः तत्र सप्तजिह्वा इति स्मृतः अग्निः तद् अधिपस्तु इद्मजिह्वः स्वयं द्वीपमेव च विभज्य सप्तवर्षाणि स्वपुत्रेभ्यः ददौ विभुः स्वयं आत्मविदां मान्यां योगचर्यां समाश्रितः तेन एव च आत्मयोगेन भगवन्तम् उपागतः शिवं च यवसं भद्रं शान्तं क्षेम अमृते तथा अभयं च इति सप्त एव तद्वर्षाणि सदा ईक्षताम् तेषु प्रोक्ता नदीः सप्त गिरयः सप्त चैव हि अरुणा नृम्णा अंगिरसी सावित्री सुप्रपादिका ऋतंबरा सत्यंबरा इति नद्यः प्रकीर्तिताः मणिकूटः वज्रकूटः इन्द्रसेनः तथैव च ज्योतिष्मान् वै सुपर्णश्च हिरण्यष्ठीव एव च मेघमाल इति ख्याताः प्लक्षद्वीपस्य पर्वताः नदीनां जलमात्रेण दर्शनस्पर्शनादिभिः निर्दोत अशेष रजसः निस्तमस्काः प्रजाः तथा हंसश्चैव पतङ्गश्च ऊर्ध्वायन इतीव च सत्याङ्गसज्ञाः चत्वारः वर्णाः प्लक्षस्य द्वीपके सहस्रायुः प्रमाणाश्च विविध उपमदर्शनाः स्वर्गद्वारं त्रयीविद्या विधिना अर्कं यजन्ति ते प्रत्नस्य विष्णोः रूपं च सत्य ऋतस्य च ब्रह्मणः अमृतस्य च मृत्योश्च सूर्यम् आत्मानं ईमहि प्रक्षादिषु च सर्वेषु पञ्चद्वीपेषु नारद आयुः इन्द्रियम् ओजश्च बलं बुद्धिः सहः अपि च विक्रमः सर्वलोकानां सिद्धिः औत्पत्तिः सदा प्लक्षद्वीपात् परं च इक्षुरसोदः सरितां पतिः प्लक्षद्वीपं समग्रं च परिवार्य अवतिष्ठते शाल्मल आख्यः ततः द्वीपश्च अस्मात् द्विगुणविस्तरः समानेन सुरा ओदेन सिन्धुना परिवेष्टितः यत्र वै
शाल्मलीवृक्षः प्लक्ष आयामः प्रकीर्तितः स्थानं तत्पक्षिराजस्य गरुडस्य महात्मनः तस्य द्वीपस्य नाथः हि यज्ञबाहुः प्रियव्रतात् जातः स एव सप्तभ्यः स्वपुत्रेभ्यः ददौद्धरां तद्वर्षाणां च नामानि कथितानि निबोधत सुरोचनं सौमनस्यं रमणं देववर्षकं पारिभद्रं तथा च आप्यायनं विज्ञातनामकम् तेषु वर्ष अद्रयः सप्त एव सरितः स्मृताः सरसः शतशृङ्गश्च वामदेवश्च कन्दकः कुमुदः पुष्पवर्षश्च सहस्रश्रुतिः एव च एते च पर्वताः सप्त नदीनामानि च उच्यते अनुमतिः सिनीवाली सरस्वती कुहुः तथा रजनी चैव नन्दा च राका इति परिकीर्तिताः तद्वर्षपुरुषाः सर्वे चातुर्वर्ण्यः समाह्वयाः क्षुतधरः वीर्यधरः वसुन्धर ईशुन्दरः भगवन्तं वेदमयं जयजन्ते सोमम् ईश्वरं स्वगोभिः पितृदेवेभ्यः विभजन् कृष्णशुक्लयोः सर्वासां च प्रजानां च राजा सोमः प्रसीदतु एवं सुरोदाद्विगुणः स्वमानेन प्रकीर्तितः घृत उदेन आवृतः सो अयं कुशद्वीपः प्रकाशते यस्मिन् आस्ते कुशस्तम्भः द्वीप आख्यकारणः ज्वलन् स्वषष्परोचिषा काष्ठाः भासयन् परितिष्ठते हिरण्यरेताः तद्वीपपतिः प्रयव्रतः स्वराट् स्वपुत्रेभ्यश्च सप्तभ्यः तद्वीपं सप्तदा अभजत् वसुश्च वसुदानश्च तथा दृढरुचिः परः नाभिगुप्तः नाभिगुप्तस्तुत्यव्रतौ विविक्तनामदेवकौ तेषां वर्षेषु सप्त एव सीमागिरिवराः स्मृताः नद्यः सप्त एव सन्ति इह तन्नामानि निबोधत चक्रः तथा चतुशृङ्गः कपिलः चित्रकूटकः देवानीकः च ऊर्ध्वरोमा द्रविणः सप्तपर्वताः रसकुल्या मधुकुल्या मित्रविन्दा तथैव च श्रुतविन्दा देवगर्भा घृतच्युत मन्दमालिके यत्पयोभिः कुशद्वीपवासिनः सर्व एव ते कुशलः कोविदश्चैव अपि अभियुक्तः तथैव च कुलकः च इति संज्ञाभिः चतुर्वर्णाः प्रकीर्तिताः जातवेदसरूपं तं देवं कर्मज कौशलैः यजन्ते देववर्याभाः सर्वे सर्वविधः जनाः परस्य ब्रह्मणः साक्षात् जातवेदो असि हव्यवाट देवानां पुरुषाङ्गानां यज्ञेन पुरुषं यज एवं यजन्ते ज्वलनं सर्वे द्वीप अधिवासिनः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायाम् अष्टमस्कन्धे भुवनकोशवर्षणे प्लाक्षद्वीप कुशद्वीपवर्णनं नाम द्वादशोऽध्यायः सर्वं जगदम्बार्पणमस्तु अथ त्रयोदशोऽध्यायः नारद उवाच शिष्टद्वीपप्रमाणं च वद सर्व अर्थदर्शन येन विज्ञातमात्रेण पर आनन्दमयः भवेत् श्रीनारायण उवाच कुशद्वीपस्य परितः घृतोद आवरणं महत् ततो बहिः क्रञ्चद्वीपः द्विगुणः स्यात् स्वमानतः क्षीरोधेन आवृतः भाति यस्मिन् क्रौञ्च अद्रिः अस्ति च नाम निर्वर्तकः सो अयं द्वीपस्य परिवर्तते यो असौ गुहस्य शक्त्या च भिन्नकुक्षिः पुरा अभवत् क्षीरोदेन आसिच्यमानः वरुणेन च रक्षितः घृतपृष्ठः नाम यस्य विभाति किल नायकः प्रियव्रतात्मजः श्रीमान् सर्वलोकनमस्कृतः स्वदीपं तो विभज्य एव सप्तदा स्व आत्मजान् ददौ पुत्रनामसु वर्षेषु वर्षपान् सन्निवेशयन् स्वयं भगवतः तस्य शरणं सञ्जगामः आमः मधुरुहश्चैव मेघपृष्ठः सुदामकः ब्राजिष्ठः लोकितार्णश्च वनस्पतिः इतीव च नगाः नद्यश्च सप्त एव विख्याता
भुवि सर्वतः शुक्लः वैवर्धमानश्च भोजनश्च उपबर्हणः नन्दश्च नन्दनः सर्वतो भद्र इति कीर्तिताः अभय अमृतौगा च आर्यका तीर्थवती इति च वृत्तिरूपवती शुक्ला पवित्रवतिका तथा एतासाम् उदकं पुण्यं चातुर्वर्ण्येन पीयते पुरुष ऋषभौ तद्वद् द्रविण आख्यश्च देवकः एते चतुर्वर्णजाताः पुरुषाः निवसन्ति तत्रत्याः पुरुषाः अपोमयं देवमयं पतिं पूर्णेन अञ्जलिना भक्त्या यजन्ते विविधक्रियाः आपः पुरुषवीर्याः स्था पुनन्ति भूः भुवः स्वः तानः पुनीत अमीवग्निः स्पृशतामात्मना भुवः इति मन्त्रजप अन्ते च स्तुवन्ति विविधैः स्तवैः एवं परस्तात् क्षीरोदात् परितश्च उपवेशितः 32 लक्ष संज्ञाक योजना आयामम् आश्रितः स्वमानेन च द्वीपो अयं दधिमण्डोदकेन च शाकद्वीपः विशिष्टो अयं यस्मिन् शाकः महीरुहः स्वक्षेत्रव्यपदेशस्य कारणं स हि नारद प्रयव्रतः अधिपः तस्य मेधातिः इति स्मृतः विभज्य 7 वर्षाणि पुत्रनामानि तेषु च 7 पुत्रान् निजान् स्थाप्य स्वयं योगगतिं गतः पुरोजवः मनः पूर्वजवो अथ पवमानकः धूम्रानीकः चित्ररेफः बहुरूपः अथ विश्वदृक् मर्यादागिरयः 7 नद्यः 7 एव कीर्तिताः ईशान उरुशृङ्गो अथ बलभद्र शतकेशर सहस्रस्रोतकः देवपालः अपि अन्ते महाशनः एते अद्रयः 7 च उक्ताः सरित्नामानि 7 च अनगा प्रथमा आयुर्दा अभयस्पृष्टिरेव च अपराजिता पञ्चपदी सहस्रश्रुतिः एव च ततो निजधृतिः च उक्ताः 7 नद्यः महा उज्ज्वलाः तद्वर्षपुरुषाः सर्वे सत्यव्रत क्रतुव्रतौ दानव्रत अनुव्रतौ च चतुर्वर्णाः उदीरिताः यजन्ति निर्धूतरजस्तमसः परं हरिम् अन्तःप्रविश्य भूतानि यः बिभर्ति आत्मकेतुभिः अन्तर्यामी ईश्वरः साक्षात् पातु नः यद्वशे इदम् परस्ताद्दधिमण्डोदात् ततस्तु बहुविस्तरः पुष्करद्वीप नाम अयं शाकद्वीप द्विसङ्गुणः स्वसमानेन स्वादु उदकेन अयं परिवेष्टितः यत्र आस्ते पुष्करं भ्राजत् चूडानिबानि च पत्राणि विशदानि इह स्वर्णपत्र अयुतायुतं श्रीमद्भगवतश्च इदम् आसनं परमेष्टिनः कल्पितं लोकगुरुणा सर्वलोकसिसृक्षया तद्वीप एक एव अयं मानसोत्तरनामकः अर्वाचीनपराचीन वर्षयोः अवधिः गिरिः उच्छ्राय आयामयः संख्या अयुतयोजनसंहिता यत्र दिक्षु च 4 चतसृषु पुराणि ह इन्द्रादिलोकपालानां यद् उपरि अर्कनिर्गमः मेरुं प्रदक्षिणी कुर्वन् भानुः पर्येति यत्र हि संवत्सरात्मकं चक्रं देव अहोरात्रतः भ्रमन् प्रयव्रतः अधिपः वीतहोत्रः स्व आत्मजकद्वयं वर्षद्वये परिस्थाप्य वर्षाणाम् अधरं क्रमात् वर्षद्वये परिस्थाप्य वर्षनामधरं क्रमात् रमणः दातकिश्चैव तद्वर्षपति उभौ कृताः स्वयं पूर्वजवत् भगवद्भक्ति तत्पराः तद्वर्षपुरुषाः ब्रह्मरूपिणं परमेश्वरं सकर्मकेन योगेन यजन्ति परिशीलिताः
यत्तत् कर्ममयं लिङ्गं ब्रह्मलिङ्गं जनः अर्चयेत् एकान्तम् अद्वयं शान्तं तस्मै भगवते नमः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रयां संहितायाम् अष्टमस्कन्धे भुवनकोशवर्णने क्रौञ्च शाक पुष्करद्वीपवर्णनं नाम त्रयोदशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ चतुर्दशोऽध्यायः। श्रीनारायण उवाच ततः परस्तादचलः लोकालोक इति नामकः अन्तराले च लोक अलोकयोः यः परिकल्पितः यावदस्ति च देवर्षेः अन्तरं मानसोत्तरात् सुमेरोः तावती शुद्धा काञ्चनी भूमिः अस्ति दर्पण उदरतुल्या सा सर्वप्राणी विवर्जिता यस्यां पदार्थः प्रहितः न किञ्चित् प्रत्युदीयते अतः सर्वप्राणिसङ्गरहिता सा च नारद लोकालोक इति व्याख्या यद् अत्र परिकल्पिता लोकालोक अन्तरे च अस्ये वर्तते सर्वदा स्थितिः ईश्वरेण स लोकानां त्रयाणाम् अन्तगः कृतः सूर्यादीनां ध्रुव अन्तानां रश्मयः यद् वशात् इह अर्वाचीनाश्च त्रीन् लोकान् आतन्वानाः कदापि हि पराचीनत्वभाजः हि न भवन्ति च नारद तावदुन्नाहन आयामः पर्वतेन्द्रः महोदयः एतावान् लोकविन्यासः अयं संस्थामानलक्षणैः कविभिः स तु 50 कोटिभिः गणितस्य च भूगोलस्य चतुर्थ अंशः लोकालोक अचलः मुने तस्य उपरि चतुर्दिक्षु ब्रह्मणा च आत्मयोनिना निवेशिता दिग्गजाः ये तन्नामानि निबोधत ऋषभः पुष्पचूडः अथ वामनः अथ अपराजितः एते समस्तलोकस्य स्थितिहेतवः ईरिताः तेषां च स्वविभूतीनां बहुवीर्य उपब्रह्मणं विशुद्धसत्त्वं च ऐश्वर्यं वर्धयन् भगवान् हरिः आस्ते सिद्धि अष्टक उपेतः विश्वक्सेनादिसंवृतः निज आयुधैः परिवृतः भुजदण्डैः समन्ततः आस्ते सकललोकस्य स्वस्थये परमेश्वरः आकल्पम् एवं वेषं स गतः विष्णुः सनातनः स्वमाया रचितस्य अस्य गोपीताय आत्मसाधनः यो अन्तः विस्तारयेतेन हि अलोक परिमाणकं व्याख्यातं यद् बहिर्लोकालोक अचल इति ईरणात् ततः परस्ताद् योगेश गतिं शुद्धां वदन्ति हि अण्डम् अद्यगतः सूर्यः द्यौ आभूम्यः यद् अन्तरं सूर्य अण्डगोळयोः मध्ये कोट्यः स्युः 25 मृते अण्ड एष एतस्मिन् जातः मार्ताण्डशब्दभाक् हिरण्यगर्भ इति यद् हिरण्य अण्डसमुद्भवः सूर्येण हि विभज्यन्ते दिशः कं द्यौः महीभिदा स्वर्ग अपवर्गौ नरकाः रस ओकांसि च सर्वशः देव तिर्यङ् मनुष्याणां सरीसृप स विरुदां सर्वजीवनिकायानां सूर्य आत्मा दृग् ईश्वरः एतावान् भूमण्डलस्य सन्निवेश उदाहृतः एतेन हि दिवहमानं वर्णयन्ति च तद्विदः द्विदलानां च निष्पौ आदीनां च दलयोः यथा अन्तरेण तयोः अन्तरिक्षं तद् उभय सन्धितं यन्मध्यगश्च भगवान् भानुः वै तपताम्बरः आतपेन त्रिलोकं च प्रतपति एव भासयन् उत्तरायणमासाद्य गतिमान्द्यं वितन्वते आरोहणस्थानम् असौ गत्वा अहः दैर्घ्यम् आचरेत् दक्षिण अयनम् आसाद्य गतिः शैघ्रयं वितन्वते अवरोहस्थानम् असौ गच्छन् ह्रस्वं दिनं चरेत् विषुवत् संज्ञम् आसाद्य गतिसाम्यं वितन्वते समस्थानम् अथ आसाद्य दिनसाम्यं करोति च यदा च मेषतुलयोः सञ्चरेत् हि दिवाकरः समानानि तु अहोरात्राणि आतनोति त्रयीमयः वृष आदिपञ्चसु यदा राशिषु अर्कः विरोचते
तदा अहानि च वर्धन्ते रात्रयः अपि ह्रसन्ति च वृश्चिक आदिषु सूर्यः हि यदा सञ्चरते रविः तदापि इमानि अहोरात्राणि भवन्ति विपर्ययात् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायाम् अष्टमस्कन्धे सूर्यगतिवर्णनं नाम चतुर्दशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ पञ्चदशोऽध्यायः। श्रीनारायण उवाच अतः परं प्रवक्ष्यामि भानोः गमनमुत्तमं शीघ्रमन्द आदिगतिभिः स्त्रीविधं गमने रवेः सर्वग्रहाणां त्रीणि एव स्थानानि सुरसत्तम स्थानं जारद्गवं मध्यं तथा ऐरावतम् उत्तरं वैश्वानरं दक्षिणतः निर्दिष्टम् इति तत्त्वतः। अश्विनी कृत्तिकायां या नागवीति इति शब्दिता रोहिणी आर्द्रा मृगशिरः गजवीति अभिधीयते पुष्य आश्लेषा तथा आदित्या वीति च ऐरावती स्मृता एताः तु वीतयः तिस्रः उत्तरः मार्गे उच्यते तथा द्वे चापि फल्गुन्यौ मघा चैव आर्षभीमथा हस्तश्चित्रा तथा स्वाति गोवीति इति तु शब्दिता ज्येष्ठा विशाखा अनुराधा वीति जारद्गवीमथा एताः तु वीतयः तिस्रः मध्यमः मार्ग उच्यते मूल आषाढ उत्तराषाढ अजवीति अभिशब्दिता श्रवणं च धनिष्ठा च मार्गी शतभिषक् तथा वैश्वानरी भाद्रपते रेवती चैव कीर्तिता एताः तु वीतयः तिस्रः दक्षिणे मार्गे उच्यते उत्तरायणमासाद्य युग अक्ष अन्तर्निबद्धयोः कर्षणं पाशयोः वायुबद्धयोः रोहणं स्मृतं तदा अभ्यन्तरगात् मण्डलात् रथस्य गतेः भवेत् मान्द्यं दिवसवृद्धिश्च जायते सुरसत्तम रात्रिह्रासश्च भवति सौम्य आयनक्रमः हि अयम्। दक्षिण अयनके पाशे प्रेरणात् अवरोहणं बहिर्मण्डलवेशेन गति शैघ्र्यं तदा भवेत् तदा दिन अल्पता रात्रिवृद्धिश्च परिकीर्तिता वैशुवे पाशसाम्यातु सम अवस्थानतः रवेः मध्यमण्डलवेशश्च साम्यं रात्रिदिनादिके आकृष्येते यदा तौ तु ध्रुवेण सम् अधिष्ठितौ तदा आभ्यन्तरतः सूर्यः भ्रमते मण्डलानि च ध्रुवेण मुच्यमानेन पुनः रश्मियुगेन तु तथैव बाह्यतः सूर्यः भ्रमते मण्डलानि च तस्मिन् मेरौ पूर्वभागे पुरी ऐन्द्री देवदानिका दक्षिणे वै संयमनी नाम यां महापुरी पश्चित् निम्लोचनी नाम वारुणी वै महापुरी तत् उत्तरे पुरी सौम्या प्रोक्ता नाम विभावरी ऐन्द्रपुर्यां रवेः प्रोक्तः उदयः ब्रह्मवादिभिः संयमन्यां च मध्याह्ने निम्लोचन्यां निमीलनं विभावर्यां निशीतः स्यात् तिग्मांशः सुरपूजितः प्रवृत्तेश्च निमित्तानि भूतानां तानि सर्वशः मेरोः चतुर्दिशं भानोः कीर्तितानि मया मुने मेरुस्थानां सदा मध्यं गत एव विभातिः सव्यं गच्छन् दक्षिणेन करोति स्वर्णपर्वतम् उदय अस्तमये चैव सर्वकालं तु सम्मुखे दिशासु अशेषासु तथा सुरर्षे विदिशासु च यैः यत्र दृश्यते भास्वान् स तेषाम् उदयः स्मृतः थिरोभावं च यत्र एति तत्र एव अस्तमनं रवेः नैव अस्तमनम् अर्कस्य न उदयः सर्वदा सतः उदय अस्तमन आख्यं हि दर्शन अदर्शनं रवेः शक्रादीनां पुरे तिष्ठन् स्पृशति एष पुरत्रयं विकर्णौ द्वौ विकर्णस्तः त्रीन् कोणान् द्वे पुरे तथा
सर्वेषां द्वीपवर्षाणां मेरुः उत्तरतः स्थितः यैः यत्र दृश्यते भानुः स एव प्राची इति च उच्यते तद् वामभागतः मेरुः वर्तते इति विनिर्णयः यदि च ऐन्द्रियाः प्रचलते घटिका दशपञ्चभिः यां यां तदा योजनानां सपादं कोटियुग्मकम् सार्धद्वादशलक्षाणि पञ्चनेत्रसहस्रकं प्रक्रामति सहस्रांशुः कालमार्गप्रदर्शकः एवं ततो वारुणीं च सौम्याम् ऐन्द्रीं सहस्रदृक् पर्येति कालचक्रात्मा द्युमणिः कालबुद्धये तथा च अन्ये ग्रहाः सोमादयः ये दिविचारिणः नक्षत्रैः सह च उद्यन्ति सह च अस्तं व्रजन्ति ते एवं मुहूर्तेन रतः भानोः 800 योजनानां 34 लक्षाणि भ्रमति प्रभुः त्रयीमयः चतुर्दिक्षु पुरीषु च समीरणात् प्रवह आख्यात् सदा कालचक्रं पर्येति भानुमान् यस्य चक्रं रथस्य एकं 12 आरं त्रिनाभिकं षण्णेमि कवयः तं च वत्सरात्मकम् ऊचिरे मेरुमूर्ध्नि तस्य अक्षः मानसोत्तरपर्वते कृत इतरविभागः यः प्रोतं तत्र रथ अङ्गकं तैलकारकयन्त्रेण चक्रसाम्यं परिभ्रमन् मानसोत्तरनाम्नि इह गिरौ पर्येति च अंशुमान् तस्मिन् अक्षे कृतं मूलं द्वितीयः अक्षः ध्रुवे कृतः तुर्यमानेन तैलस्य यन्त्र अक्षवत् इति ईरितः कृत उपरितनोः भागः सूर्यस्य जगतां पतेः रथनीडस्तु 36 लक्षयोजनम् आयतः तत्तुर्यभागतः सोऽयं परिणाहेन कीर्तितः तावान् अर्करथस्य अत्र युगः तस्मिन् हयाः शुभाः सप्तच्छन्दोभिः छन्द अभिधानाश्च सूरसूतेन योजिताः वहन्ति देवम् आदित्यं लोकानां सुखहेतवे पुरस्तात् सवितुः सूतः अरुणः पश्चात् नियोजितः सौत्ये कर्मणि संयुक्तः वर्तते गरुड अग्रजः तदा एव बालकिल्य आख्याः ऋषयः अङ्गुष्ठपर्वकाः प्रमाणेन परिख्याताः 60,000 स्तुवन्ति पुरतः सूर्यं सूक्तवाक्यैः सुशोभनैः तथा च अन्ये च ऋषयः गन्धर्वाः अप्सर उरगाः ग्रामण्यः यातु दानाश्च देवाः सर्वे परेश्वरम् एकशः सप्त मासी विरोचनं सार्धलक्षोत्तरं कोटिनवकं भूमिमण्डलं 2,000 योजनानां स गव्यूत्तरं क्षणात् पर्येति देवदेवेशः विश्वव्यापी निरन्तरम् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायाम् अष्टमस्कन्धे भुवनकोशवर्णने सूर्यगतिवर्णनं नाम 15ोऽध्यायः सर्वं जगदम्बार्पणमस्तु। अथ 16ोऽध्यायः श्रीनारायण उवाच अथात श्रूयतां चित्रं सोमादीनां गमादिकं तद्गति अनुसृता नृणां शुभाशुभनिदर्शना यथा कुलालचक्रेण भ्रमतां सह तद् आश्रयाणां च गतिः अन्या कीट आदीनां भवेत् एवं हि राशिवृन्देन कालचक्रेण तेन च मेरुं दूरं च सरतां प्रादक्षिण्येन सर्वदा ग्रहाणां भानुमुख्यानां गतिः अन्या एव दृश्यते नक्षत्र अन्तर्गामित्वात् वा अन्तरे गमनं तथा गतिद्वयं च अविरुद्धं सर्वत्र एष विनिर्णयः स एव भगवान् आदिपुरुषः लोकभावनः नारायणः अखिल आधारः लोकानां स्वस्थये भ्रमन् कर्मशुद्धिनिमित्तं तु आत्मानं वै त्रयीमयं कविभिश्चैव वेदेन विजिज्ञास्यः अर्कदा भवत् षट्सु क्रमेण ऋतुषु वसन्तादिषु च स्वयं यथा उपजोषं ऋतुजान् गुणान् वै विददाति च
तम एनं पुरुषाः सर्वे त्रय्या च विद्यया सदा वर्णाश्रम आचारपथा तथा आम्नातैः च कर्मभिः उच्च अवचैः श्रद्धया च योगानां च विधानकैः अंजसा च यजन्ते ये श्रेयः विन्दन्ति ते मतम् अथ एष आत्मा श्लोकानां द्यौ आभूमि अंतरेण च कालचक्रगतः भुङ्क्ते मासान् 12 राशिभिः संवत्सरस्य अवयवान् मासः पक्षद्वयं दिवा नक्तं च इति सपादऋक्षद्वयम् इति उपदिश्यते यावता षष्ठम् अंशं च भुञ्जीत ऋतुः उच्यते संवत्सरस्य अवयवः कविभिश्च उपवर्णितः यावता अर्धेन च आकाशवीत्यां प्रचरते रविः तं प्राक्तनाः वर्णयन्ति अयनं मुनिपूजिताः अथ यावत् नभोमण्डलं सः प्रतिगच्छति कार्ष्ण्येन सह भुञ्जीत कालं तं वत्सरं विदुः संवत्सरं परिवत्सरं इडावत्सरं एव च अनुवत्सरं इद्वत्सरम् इति पञ्चकम् ईरितं भानोः मान्द्य शैग्र्य समगतिभिः कालवित्तमैः एवं भानोः गतिः प्रोक्ता चन्द्रादीनां निबोधत एवं चन्द्र अर्करश्मिभ्यः लक्षयोजनम् ऊर्ध्वतः उपलभ्यमानः मित्रस्य संवत्सरभुजिं च सह पक्षाभ्यां च ओषधीनाथः भुङ्क्ते मासभुजिं च सह सपादभाभ्यां दिवसभुक्तिं पक्षभुजिं चरेत् एवं शीघ्रगतिः सोमः भुङ्क्ते नूनं चक्रकं पूर्यमाण कलाभिश्च अमराणां प्रीतिमावहन् क्षीयमाण कलाभिश्च पितॄणां चित्तरञ्जकः अहोरात्राणि तन्वानः पूर्व अपर सुगस्रकैः सर्वजीवनिकायस्य प्राणः जीवः स एव हि भुङ्क्ते च एक नक्षत्रं मुहूर्त 30 विभुः स एव षोडशकलः पुरुषः अनादिः उत्तमः मनोमयः अपि अन्नमयः अमृतधामा सुधाकरः देव पितृ मनुष्य आदि सरीसृप सविरुदां प्राण आप्यायन शीलत्वात् सर्वमय उच्यते ततो बचक्रं भ्रमति योजनानां 300तः मेरुप्रदक्षिणेन एव योजितं च ईश्वरेण तु 28 संख्यानि गणितानि सह अभिजित् ततः शुक्रः 200 योजनानाम् अथ उपरि पुरः पश्चात् सह एव असौ अर्कस्य परिवर्तते शीघ्र मंद समानाभिः गतिभिः विचरन् विभुः लोकानाम् अनुकूलः अयं प्रायः प्रोक्तः शुभावहः वृष्टिविष्ठम्भ शमनः भार्गवः सर्वदा मुने शक्राद्बुधः समाख्यातः योजनानां 200तः शीघ्र मंद समानाभिः गतिभिः शुक्रवत्सदा यदा अर्कात् व्यतिरिच्येत सौम्यः प्रायेण तत्र तु अतिवात अभ्रपातानां वृष्ट्यादि भयसूचकः उपरिष्टात् ततः भौमः योजनानां 200तः पक्षैः त्रिभिः सो अयं भुङ्क्ते राशीन् अत एकशः 12 अपि च देवर्षे यदि वक्रः न जायते प्रायेण अशुभकृत् सो अयं ग्रह ओगानां च सूचकः ततो 200 मानेन योजनानां च गीष्पतिः एकस्मिन् अथो राशौ भुङ्क्ते संवत्सरं चरन् यदि वक्रः भवेत् नैव अनुकूलः ब्रह्मवादिनां ततः शनैश्चरः घोरः लक्षद्वयपरोभितः योजनैः सूर्यपुत्रः अयं 30 मासैः परिभ्रमन् एकराशौ पर्येति सर्वान् राशीन् महाग्रहः सर्वेषाम् अशुभः मन्दः प्रोक्तः कालविदाम्बरैः तथा उत्तरतः प्रोक्तम् 11 सुलक्षकैः
एकादशसु लक्षकैः योजनैः परिसङ्ख्यातं सप्तऋषीणां च मण्डलं लोकानां संभावयन्तः मुनयः सप्तते मुने यत्तद् विष्णुपदं स्थानं दक्षिणं प्रक्रमन्ति ते इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायाम् अष्टमस्कन्धे सोमादिगतिवर्णनं नाम षोडशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ सप्तदशोऽध्यायः। श्रीनारायण उवाच अथ ऋषिमण्डलात् ऊर्ध्वं योजनानां प्रमाणतः लक्षैः त्रयोदशमितैः परमं वैष्णवं पदं महाभागवतः श्रीमान् वर्तते लोकवन्दितः औत्थानपादिः इन्द्रेण वह्निना कश्यपेन च धर्मेण सह च एव आस्ते समकालयुजा ध्रुवः बहुमानं दक्षिणतः कुर्वद्भिः प्रेक्षकैः सदा आजीव्यः कल्पजीवानाम् उपास्ते भगवत्पदं ज्योतिर्गणानां सर्वेषां ग्रहनक्षत्रबाधिनां कालेन अनिमेषेण अयम् अभ्राम्यतां व्यक्तरं रंहसा अवष्टम्बस्थाणुः इव विहितश्च ईश्वरेण सह भासते भासयन् भासा स्वीयया देवपूजितः मेडिस्तम्भे यथा युक्ताः पशवः कर्षण अर्तकाः मण्डलानि चरन्ति इमे सवनत्रितयेन च एवं ग्रहादयः सर्वे भगणाद्याः यथाक्रमम् अन्तर्बहिः विभागेन कालचक्रे नियोजिताः ध्रुवमेव अवलम्ब्य आशु वायुना उदीरिताश्च ते आकल्पान्तं च क्रमन्ति खे श्येन आद्याः खगा इव कर्मसारतयः वायुवशगाः सर्व एव ते एवं ज्योतिर्गणाः सर्वे प्रकृतेः पुरुषस्य च संयोग अनुगृहीताः ते भूमौ न निपतन्ति च ज्योतिश्चक्रं केचित् एतत् शिशुमारस्वरूपकं स उपयोगं भगवतः योगधारणकर्मणि यस्य अर्वाक्षिरसः कुण्डलीभूतवपुषः मुने पुच्छ अग्रे कल्पितः यो अयं ध्रुवः उत्तानपादजः लाङ्गूले अस्य च सम्प्रोक्तः प्रजापतिः अकल्मषः अग्निः इन्द्रश्च धर्मश्च तिष्ठन्ते सुरपूजिताः दाता विदाता पुच्छ अन्ते कट्यां सप्त ऋषयः ततः दक्षिणावर्तभोगेन कुण्डलाकारम् ईयुषः उत्तरायण आभानि इह दक्ष पार्श्वेषु अर्पितानि च दक्षिणायनबानि इह सव्ये पार्श्वे अर्पितानि च कुण्डलाभोगवेशस्य पार्श्वयोः उभयोः अपि समसंख्याश्च अवयवाः भवन्ति कजनन्दन अजवीति पृष्ठभागे आकाशसरित उदरे पुनर्वसुश्च पुण्यश्च श्रोण्यौ दक्षिणवामयोः पुनर्वसुश्च पुष्यश्च श्रोण्यौ दक्षिणवामयोः आद्रा आश्लेषे पश्चिमयोः पादयोः दक्षवामयोः अभिजित् च उत्तराषाढा नासयोः दक्षवामयोः यथासंख्यं च देवर्षे श्रुतिश्च जलभं तथा कल्पिते कल्पनाविद्भिः नेत्रयोः दक्षवामयोः धनिष्ठा चैव मूलं च कर्णयोः दक्षवामयोः मगादीनि अष्टभानि इह दक्षिण अयनगानि च युञ्जीत वामपार्श्वीय वङ्क्रिषु क्रमतो मुने तथा एव मृगशीर्षादीनि उदग्भानि च यानि हि दक्षपार्श्वे वङ्क्रिकेषु प्रतिलोम्येन योजयेत् शतधारा तथा ज्येष्ठा स्कन्दयोः दक्षवामयोः अगस्तिश्च उत्तर अहनौ अधरायां हनौ यमः मुखेषु अंगारकः प्रोक्तः मंदः प्रोक्तः उपस्तके बृहस्पतिश्च ककुदी वक्षसि अर्कः ग्रहाधिपः नारायणश्च हृदये चन्द्रः मनसि तिष्ठति स्तनयोः अश्विनौ नाभ्यां
उशनाः परिकीर्तितः बुधः प्राण अपानयोश्च गले राहुश्च केतवः सर्व अङ्गेषु तथा रोमकूपे तारागणाः स्मृताः एतद् भगवतः विष्णोः सर्वदेवमयं वपुः सन्ध्यायां प्रत्यहं ध्यायेत् प्रयतः भाग्यतः मुनिः निरीक्षमाणः च उत्तिष्ठेत् मन्त्रेण अनेन धीश्वरः नमो ज्योतिर्लोकाय कालाय अनिमिषां पतये महापुरुषाय अभिधीमहि इति गृहऋक्षतारामय आदिदैविकं पाप अपहं मन्त्रकृतां त्रिकालं नमस्यतः स्मरतः वा त्रिकालं नश्येत तत्कालज्जम् आशु पापम् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायाम् अष्टमस्कन्धे ध्रुवमण्डलसंस्थानवर्णनं नाम सप्तदशोऽध्यायः सर्वं जगदम्बार्पणमस्तु। अथ अष्टादशोऽध्यायः श्रीनारायण उवाच अधस्तात् सवितुः प्रोक्तम् अयुतं राहुमण्डलं नक्षत्रवच्चरति च संहिकेयः अथ दर्शनः सूर्य चन्द्रसोः एव मर्दनः सिंहिकासुतः अमरत्वं च केडत्वं लेभे यः विष्णु अनुग्रहात् यद् अधः तरणेः बिम्बं तपतः योजन अयुतं तच्छादकः असुरः ज्ञेयः अपि अर्कसाहस्रविस्तरं त्रयोदशसहस्रं तु सोमस्य आच्छादकः ग्रहः यः पर्वसमये वैर अनुबन्धी चादकः अभवत् सूर्य आचन्द्रमसोः दूरात् भवेत् छादनकारकः तन्निशम्य उभयत्रापि विष्णुना प्रेरितं स्वकं चक्रं सुदर्शनं नाम ज्वालामाला अतिभीषणं तत्तेजसा दुस्सहेन समन्तात् परिवारितं मुहूर्तः उद्विजमानस्तु दूरात् चकितमानसः आरात् निवर्तते सः अयम् उपराग इतीवः उच्यते लोकमध्ये तु देवर्षे अवबुध्यतां ततः अधस्तात् सम् आख्याताः लोकाः परमपावनाः सिद्धानां चारणानां च विद्याधराणां च सप्तम योजन अयुतविख्याताः लोकाः पुण्यनिषेविताः ततो अपि अधस्तात् देवर्षे यक्षाणां च स राक्षसां पिशाचप्रेतभूतानां विहार अजिरम् उत्तमम् अन्तरिक्षं च तत्प्रोक्तं यावद् वायुः प्रभातिः यावद् मेघाः ततः उद्यन्ति तत्प्रोक्तं ज्ञानकोविदैः ततो अधस्ताद् योजनानां शतं यावद् द्विजोत्तम पृथिवी परिसङ्ख्याता सुपर्णशेन सारसाः हंसादयः उत्पतन्ति पार्थिवाः पृथिवी भवाः भूसन्निवेश अवस्थानं यदावत् उपवर्णितम् अधस्ताद् अवनेः सप्त देवर्षे विवराः स्मृताः एकशः योजनानाम् आयाम उश्रायतः पुनः अयुत अन्तरविख्याताः सर्वऋतुसुखदायकाः अतलं प्रथमं प्रोक्तं द्वितीयं वितलं तथा तृतीयं सुतलं प्रोक्तं चतुर्थं वैतलातलं महातलं पञ्चमं च षष्ठं प्रोक्तं रसातलं सप्तमं विप्रपातालं सप्त एते विवराः स्मृताः एतेषु बिलसुर्गेषु दिवः अपि अधिकमेव च कामभोग ऐश्वर्य सुख समृद्ध भुवनेषु च नित्य उद्यानविहारेषु सुख आस्वादः प्रवर्तते दैत्याश्च काद्रवेयाश्च दानवाः बलशालिनः नित्यप्रमृदिताः रक्ताः कळत्र अपथ्य बन्धुभिः सुहृद्भिः अनुजीव आद्यैः संयुताश्च गृहेश्वराः ईश्वरात् प्रतिहतकामाः मायाविनश्च ते निवसन्ति सदा हृष्टाः सर्वऋतुसुखसंयुताः मयेन मायाविमुना येषु च निर्मिताः प्रकामशः भक्ताः मणिप्रवरशालिनः विचित्रभवन अट्टाल गोपुर आद्याः सहस्रशः सभाचत्वर चैत्यादि शोभाढ्याः सुरदुर्लभाः नाग असुराणां मिथुनैः पारावतसारिकैः कीर्ण कृत्रिमभूमिश्च विवरेश गृह उत्तमैः
अलङ्कृताः चकासन्ति उद्यानानि महान्ति च मनःप्रसन्नकारिणी फलपुष्पविशालिभिः ललनानां विलास अर्हस्थानैः शोभितबाञ्जी च नानाविहङ्गमव्रात संयुक्त जलराशिभिः स्वच्छ अर्णपूरितह्रदैः पाठीन सम अलङ्कृतैः जलजन्तुक्षुब्ध नीरजातैः अनेकशः कुमुद उत्पलकल्हार नीलरक्तोत्पलैः तथा तेषु कृतनिकेतानां विहारैः सङ्कुलानि च इन्द्रिय उत्सवकारैश्च तथैव विविधैः स्वरैः अमराणां च परमां श्रियं च अतिशयन्ति च यत्र नैव भयं क्वापि काल अङ्गैः दिनरात्रिभिः यत्र अहिप्रवराणां च शिरस्तैः मणिरश्मिभिः नित्यं तमः प्रबोध्येत सदा प्रस्फुटकान्तिभिः न वा एतेषु वसतां दिव्यवोषधि रसायनैः रस अन्नपान स्नान आद्यैः न आदयः न च व्याधयः वलिफलित जीर्णत्व वैवर्ण्य स्वेदगन्धताः अनुत्साहवयः अवस्थान बाधते कदाचन कल्याणानां सदा तेषां न च मृत्युभयं कुतः भगवत्तेजसः अन्यत्र चक्रात् च एव सुदर्शनात् यस्मिन् प्रविष्टे दैतेय वधूनां गर्भराशयः प्रायः भयात् पतन्ति एव स्रवन्ति ब्रह्मपुत्रक इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायाम् अष्टमस्कन्धे राहुमण्डलादि अवस्थानवर्णनं नाम अष्टादशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ एकोनविंशोऽध्यायः। श्रीनारायण उवाच प्रथमे विवरे विप्र अतल आख्ये मनोरमे मयपुत्रः बलः नाम वर्तते अखर्वगर्वकृत् षण्णवत्यः येन सृष्टा मायाः सर्वार्थसाधिकाः मायाविनः याश्च सद्यः धारयन्ति च काश्चन जृम्भमाणस्य यस्य एव बलस्य बलशालिनः स्त्रीगणाः उपपद्यन्ते त्रयलोकविमोहनाः पुंश्चल्यश्चैव स्वैरिण्यः कामिन्यश्च इति विश्रुताः या वै बिल अयनं प्रेष्ठं प्रविष्टं पुरुषं रहः रसेन हाटक आख्येन साधयित्वा प्रयत्नतः स्वविलास अवलोक अनुराग स्मित विगूहनैः संलाप विभ्रम आद्यैश्च रमयन्ति अपि ताः स्त्रियः यस्मिन् उपयुक्ते जनः मनुते बहुधा स्वयम् ईश्वरो अहं सिद्धः नाग अयुतबलः महान् आत्मानं मन्यमानः सन् मदान्ध इव कथ्यते एवं प्रोक्ता स्थितिः च अत्र अतलस्य च नारद द्वितीय विवरस्य अत्र वितलस्य निबोधत भूतल अधस्थले चैव वितले भगवान् भवः हाटकेश्वर नाम अयं स्वपार्षदगणैः वृतः प्रजापतिकृतस्य अपि सर्गस्य ब्रह्मणाय च भवान्यामिति निभूय आस्ते देवादिपूजितः भवयोः वीर्यसम्भूताः हाटकी सरिदुत्तमा समिद्धः मरुतावह्निः ओजसा पिबतीवहि तन्निष्ट्यूतं हाटक आख्यं सुवर्णं दैत्यवल्लभं दैत्याङ्गनाः भूषणार्हं सदा तं धारयन्तिः तद्बिल अधस्थलात् प्रोक्तं सुतल आख्यं बिलेश्वरं पुण्यश्लोकः बलिः नाम आस्ते वैरोचनी मुने महेन्द्रस्य च देवस्य चिकीर्षुः प्रियमुत्तमं त्रिविक्रमः अपि भगवान् सुतले बलिम् आनयत् त्रैलोक्यलक्ष्मीम् आक्षिप्य स्थापितः किल दैत्यराट् इन्द्रादिषु अपि अलब्धा या सा श्रीः तम् अनुवर्तते तमेव देवदेवेशम् आराधयति भक्तितः व्यपेतसाध्वसः अद्यापि वर्तते सुतलाधिपः भूमिदानफलं हि एतत् पात्रभूते अखिलेश्वरे वर्णयन्ति महात्मानः न एतद् युक्तं च नारद वासुदेवे भगवती पुरुषार्थप्रदे हरौ एतद् दानफलं विप्र सर्वथा न हि युज्यते यस्य एव देवदेवस्य नाम अपि विवशः गृह्णन् स्वकीय कर्मबन्धीय गुणान्
विदुनुते अञ्जसां यत्क्लेशबन्धहानाय साङ्ख्ययोगादिसाधनं कुर्वते यतयः नित्यं भगवति अखिलेश्वरे न च अयं भगवान् अस्मान् अनुजग्राह नारद मायामयं च भोगानाम् ऐश्वर्यं व्यतनोत्परं सर्वक्लेश अधिहेतुं तद् आत्म अनुस्मृतिमोशनं यं साक्षात् भगवान् विष्णुः सर्व उपायवित् ईश्वरः याञ्छाचलेन अपहृतं सर्वस्वं देहशेषकम् अप्राप्त अन्य उपाय ईशः पाशैः वरुणसम्भवैः बन्धयित्वा अवमुच्य अपि गिरिधर्याम् इव अब्रवीत् असौ इन्द्रः महामूढः यस्य मन्त्री बृहस्पतिः प्रसन्नम् इमम् अत्यर्थम् अयाचत लोकसम्पदं त्रैलोक्यम् इदम् ऐश्वर्यं कियदेव अतितुच्छकम् आशिषां प्रभवं मुक्त्वा यः मूढः लोकसम्पदि अस्मत्पितामहः श्रीमान् प्रह्लादः भगवत्प्रियः दास्यं वव्रे विभोः तस्य सर्वलोक उपकारकः पित्रयम् ऐश्वर्यम् अतुलं दीयमानं च विष्णुना पितरि उपरते वीर न एव ऐच्छत् भगवत्प्रियः तस्य अतुल अनुभावस्य सर्वलोक उपधीमतः अस्मद्विदः न अल्पपक्व इतरदोषः अवगच्छति एवं दैत्यपतिः सो अयं बलिः परमपूजितः सुतले वर्तते यस्य द्वारपालः हरिः स्वयम् एकदा दिग्विजये राजा रावणः लोकरावणः प्रविशन् सुतले येन भक्त अनुग्रहकारिणा पाद अङ्गुष्ठेन प्रक्षिप्तः योजन अयुतम् अत्र हि एवं भूत अनुभावो अयं बलिः सर्वसुख एकबुक् आस्ते सुतलराजस्तः देवदेव प्रसादतः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायाम् अष्टमस्कन्धे अथलवितलसुतललोकवर्णनं नाम एकोनविंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ विंशोऽध्यायः। श्रीनारायण उवाच ततो अधस्तात् विवरकं तलातलम् उदीरितं दानवेन्द्रः मयः नाम त्रिपुराधिपतिः महान् त्रिलोक्याः शङ्करेण अयं पालितः दग्धपूः त्रयः देवदेव प्रसादात्तो लब्धराज्य सुख आस्पदः आचार्यः मायिनां सो अयं नाना मायाविशारदः पूज्यते राक्षसैः घोरैः सर्वकार्य समृद्धये ततो अतस्तात् सुविख्यातं महातलम् इति स्फुटं सर्पाणां काद्रवेयाणां गणः क्रोधवशः महान् अनेकशिरसां विप्र प्रधानान् कीर्तयामि ते कुहकः तक्षकः चैव शुषेण कालियः तथा महाभोगाः महासत्त्वाः क्रूराः क्रूरस्वजातयः पतत्रिराजाधिपतेः उद्विग्नाः सर्व एव ते स्वकलत्र अपत्य सुहृत् कुटुम्बस्य च सङ्गताः प्रमत्ताः विहरन्ति एव नाना क्रीडविशारदाः ततो अधस्ताच्च विवरे रसातल समाह्वये दैतेयाः निवसन्ति एव पणयः दानवाश्चये निवातकवचा नाम हिरण्यपुरवासिनः कालेया इति च प्रोक्ताः प्रत्यनीकाः हविर्भुजां ओजश्चय च उत्पत्त्या एव साहसिनः तथा सकलेशस्य च हरेः तेजसा हत विक्रमाः बिलेशया इव सदा विवरे निवसन्ति ये वै वाग्भिः सरमया शक्रदूत्या निरन्तरं मन्त्रवर्णाभिः असुराः ताडिता बिभ्यति स्म ततो अपि अधस्तात् पाताले नागलोक अधिपालकाः वासुकिप्रमुखाः शङ्ख कुलिक श्वेत एव च धनञ्जयः महाशङ्कः धृतराष्ट्रः तथैव च शङ्खचूडः कम्बल अश्वतरः देव उपदत्तकः महा अमर्षाः महाभोगाः निवसन्ति विष उल्बणाः पञ्चमस्तकवन्तश्च फणासप्तक विभूषिताः
केचित् दशपणाः केचित् शतशीर्षाः तथा अपरे सहस्रशिरसः केऽपि रोचिष्णु मणिधारकाः पातालरन्ध्रतिमिरनिकरं स्वमरीचिभिः विदमन्ति च देवर्षे सदा सञ्जातमन्यवः अस्य मूलप्रदेशे हि 30,000 अन्तरे योजनैः परिसङ्ख्याते तामसी भगवत्कला अनन्त आख्यासम् आस्ते हि सर्वदेव पूजिता अहम् इति अभिमानस्य लक्षणं यं प्रचक्षते सङ्कर्षणं सात्वतीयाः कर्षणं द्रष्टदृश्ययोः इदं भूमण्डलं यस्य सहस्रशिरसः प्रभो अनन्तमूर्तेः शेषस्य द्रियमाणं च शीर्षके पृथ्वीगोलम् अशेषं हि सिद्धार्थ इव लक्ष्यते यस्य कालेन देवस्य संजिगीर्षोः समं विभोः चराचरं भुवोः अन्तः विवरात् उदपद्यथ साङ्कर्षणः नाम रुद्रः व्यूह एकादश शोभितः त्रिलोचनश्च त्रिशिकं शूलम् उत्तम्बयन् स्वयम् उतदिष्ठत् महासत्त्वः महाभूतक्षयङ्करः यस्य अङ्घ्रिकमलद्वन्द्वशोण अच्छनखमण्डले विराजत मणिबिम्बेषु महा अहिपतयः अनिशम् एकान्तभक्तियोगेन सह सात्वतपुङ्गवैः प्रणमन्तः स्वमूर्ध्ना ते स्वमुखानि समीक्षते स्फुरत्कुण्डलमाणिक्यप्रभामण्डलभाञ्जी अपि सुकपोलानि चारूणि गण्डस्थलद्युमन्ति च नागराजकुमार्यः अपि चारु अङ्गविलसत्विषः विशदैः विपुलैः तद्वत् धवलैः सुभगैः तथा रुचिरैः भुजदण्डैश्च शोभमाना इतस्ततः चन्दन अगुरु काश्मीर पङ्कलेपेन भूषिताः तद् अभिमर्शसञ्जात काम आवेशसमायुताः ललितस्मितसंयुक्ताः सव्रीडं लोकयन्ति च अनुराग मद उन्मत्त विगूर्ण अरुणलोचनं करुणावलोकनेत्रं च आशासानाः तथा आशिषः सः अनन्तः भगवान् देवः अनन्तसत्त्वः महा आशयः अनन्तगुणवार्धिश्च आदिदेवः महाद्युतिः संहृत अमर्षरोषादिवेगः लोकशुभाय च आस्ते महासत्त्वनिधिः सर्वदेव प्रपूजितः ध्यायमानः सुरैः सिद्धैः असुरैश्च उरगैः तथा विद्याधरैश्च गन्धर्वैः मुनिसङ्गैश्च नित्यशः अनारथ मद उन्मत्त लोकविह्वललोचनः वाक्य अमृतेन विबुधान् स्वपार्षदगणान् अपि आप्यायमानः स विभुः वैजयन्तीं स्रजं ददत् अम्लान अभिनवैः स्वच्छैः तुलसीदलसञ्चयैः माद्यन्मधुकरव्रात घोषश्रीसंयुतं सदा नीलवासा देवदेवः एककुण्डलभूषितः हलस्य ककुदी न्यस्तसुपीवरभुजः अव्ययः महेन्द्रः काञ्चनीं यद्वत् वरत्रां च मतङ्गमः उदारलीलः देवेशः वर्णितः सात्वत ऋषभैः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायाम् अष्टमस्कन्धे तलातलादिलोकवर्णने अनन्तवर्णनं नाम 20ोऽध्यायः। सर्वं जगदम्बार्पणमस्तु।